ఓం శ్రీ సాయిరామ్. వేదపురుషుడైన భగవాన్ శ్రీ సత్యసాయి బాబా వారి పాదార విందాలకు శతకోటి ప్రణామాలు సమర్పించుకుంటూ ఈనాటి వేదం శిక్షణ తరగతికి మీ అందరినీ సాదరంగా ఆహ్వానిస్తున్నాం. ఈనాడు మనం పురుష సూక్తం యొక్క 3వ ఆఖరి భాగంలోకి ప్రవేశిద్దాం. ప్రవేశించే ముందు గణపతి ప్రార్థనతో కార్యక్రమాన్ని ప్రారంభించుకుందాం. गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु. गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः. हरिः ओम्. పురుష సూక్తం 3వ భాగాన్ని శాంతి మంత్రంతో ప్రారంభిద్దాం. ఓం తచ్చయోరావృణీమహే गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे. ॐ शान्ति शान्ति शान्ति. ఒక్కొక్క లైను చెప్తాను, దాన్ని 2 సార్లు మీరు రిపీట్ చేయండి. వేదాహమేతం పురుషం మహాంతం वेदाहमेतं पुरुषं महान्तं वेदाहमेतं पुरुषं महान्तम् ఆదిత్యవర్ణం తమసస్తు పారే आदित्यवर्णं तमसस्तु पारे आदित्यवर्णं तमसस्तु पारे సర్వాణి రూపాణి విచిత్య धीरः सर्वाणि रूपाणि विचित्य धीरः सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते नामानि कृत्वाभिवदन् यदास्ते नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारा धाता पुरस्ताद्यमुदा जहारा धाता पुरस्ताद्यमुदा जहारा शक्रः प्रविद्वान् प्रदिशश्च तस्रः शक्रः प्रविद्वान् प्रदिशश्च तस्रः शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति तमेवं विद्वानमृत इह भवति तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते नान्यः पन्था अयनाय विद्यते नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः यज्ञेन यज्ञमयजन्त देवाः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तानि धर्माणि प्रथमान्यासन् तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते ते हनाकं महिमानः सचन्ते
ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः यत्र पूर्वे साध्याः सन्ति देवाः यत्र पूर्वे साध्याः सन्ति देवाः మనం వేదాహమేతం పురుషం మహాంతం అక్కడి నుంచి ఇక్కడి వరకు మనం కలిపి ఒకసారి చెప్పుకుందాం. ఓం వేదాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం తమసస్తు పారే సర్వాణి రూపాణి విచిత్య ధీరః నామాని కృత్వాభివదన్ యదాస్తే धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यै रसाच्च अद्भ्यः सम्भूतः पृथिव्यैरसाच्च अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि विश्वकर्मणः समवर्तताधि विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विददद्रूपमेति तस्य त्वष्टा विददद्रूपमेति तस्य त्वष्टा विददद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे तत्पुरुषस्य विश्वमाजानमग्रे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् वेदाहमेतं पुरुषं महान्तम् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् आदित्यवर्णं तमसः परस्तात् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति तमेवं विद्वानमृत इह भवति तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय नान्यः पन्था विद्यते यनाय नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः प्रजापतिश्चरति गर्भे अन्तः प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते अजायमानो बहुधा विजायते अजायमानो बहुधा विजायते మనం అభ్యః సంభూత అక్కడి నుంచి ఇక్కడ వరకు మనం చెప్పుకుందాం ఒకసారి. అభ్యః సంభూతః పృథివ్యైరసాచ్చ విశ్వకర్మణः సమవర్తతాధి తస్య త్వష్టా విదదద్రూపమేతి तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम्
तस्य धीराः परिजानन्ति योनिम् तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः मरीचीनां पदमिच्छन्ति वेधसः मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवेभ्य आतपति यो देवेभ्य आतपति यो देवानां पुरोहितः यो देवानां पुरोहितः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः पूर्वो यो देवेभ्यो जातः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये नमो रुचाय ब्राह्मये नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः ऋचं ब्राह्मं जनयन्तः ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् देवा अग्रे तदब्रुवन् देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् यस्त्वैवं ब्राह्मणो विद्यात् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे तस्य देवा असन्वशे तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ ह्रीश्च ते लक्ष्मीश्च पत्न्यौ ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे अहोरात्रे पार्श्वे अहोरात्रे पार्श्वे नक्षत्राणि रूपं नक्षत्राणि रूपं नक्षत्राणि रूपम् अश्विनौ व्यात्तम् अश्विनौ व्यात्तम् अश्विनौ व्यात्तम् इष्टं मनिषाणा इष्टं मनिषाणा इष्टं मनिषाणा अमुं मनिषाणा अमुं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा सर्वं मनिषाणा सर्वं मनिषाणा మనం తస్య ధీరాః పరిజానంతి యోనిం అక్కడి నుండి ఇక్కడి వరకు కలిపి ఒకసారి చెప్పుకుందాం. తస్య ధీరాః పరిజానంతి యోనిం मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा. మనం ఈనాడు చెప్పుకున్నటువంటి భాగం వేదాహమేతం పురుషం మహాంతం. అక్కడి నుంచి ఇక్కడి వరకు ఒకసారి చెప్పుకొని మొత్తం పురుష సూక్తాన్ని శాంతి మంత్రంతో సహా ఒకసారి మనం కలిపి చెప్పుకుందాం. వేదాహమేతం పురుషం మహాంతం
आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यातम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा. ఈనాటి ఈ పురుష సూక్తం యొక్క శిక్షణా తరగతిని ముగించే ముందు మొత్తం పురుష సూక్తాన్ని మనం కలిపి ఒకసారి చెప్పుకుందాం. శాంతి మంత్రంతో సహా కొంచెం శృతిని పెంచుకొని కలిపి ఏకస్వరంతో మనం చెప్దాం. ఓం తచ్చయ్యోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्येनातिरोहति एतावानस्य महिमा अथोज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयित्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता
वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्रन् पुरुषम् पशुम् तैयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतम् पृषदाज्यम् पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यदधुः कदिधा व्यकल्पयन् मुखम् किमस्य कौ बाहू कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोऽद्यौ समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे
ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाणा अमुम् मनिषाणा सर्वम् मनिषाणा तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ శాంతి శాంతి శాంతి. వచ్చే వారం మరొక చక్కని వేదమంత్రంతో తిరిగి మళ్ళీ కలుసుకుందాము. ఈనాటి కార్యక్రమాన్ని ముగించే ముందు క్షమా ప్రార్థనా మంత్రాన్ని చెప్పుకుందాం. ఓం యదక్షరపదభ్రష్టం మాత్రాహీనం తు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవా నారాయణ నమోస్తుతే. విసర్గబిందుమాత్రాణి పదపాదాక్షరాణి చ న్యూనాని చాతిరిక్తాని క్షమస్వ సాయీశ్వర. అపరాధసహస్రాణి క్రియంతే హర్నిశం మయా దాసోయమితి మాం మత్వా క్షమస్వ సాయీశ్వర. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. తస్మాత్ కారుణ్య భావేన రక్ష రక్ష సాయీశ్వర. హరి ఓం తత్సత్ శ్రీ సాయీశ్వరార్పణమస్తు. ఓం శాంతి శాంతి శాంతి.